वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतम्। मम नाम चिर्रावूरि कृष्णानन्तपद्मनाभः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य शृङ्गेरीस्थस्य राजीवगान्धीपरिसरस्य व्याकरणविभागे प्राध्यापकः अस्मि। सम्प्रति वयं परिभाषेन्दुशेखरस्य क्वचित् स्वार्थिकाः प्रकृतितो लिङ्गवचनान्यतिवर्तन्ते इति परिभाषाम् एवं समासान्तविधिः अनित्यः इति परिभाषां तथैव सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषायाम् अर्धं भागञ्च पठामः। अस्मिन् पाठे मुख्यांशाः वर्तन्ते क्वचित् स्वार्थिकाः प्रकृतितो लिङ्गवचनान्यतिवर्तन्ते इति परिभाषायाः अर्थः कः इति, एवं तस्याः परिभाषायाः किं ज्ञापकं भवति इति विषयं, तथैव समासान्तविधिः अनित्यः इत्यस्याः परिभाषायाः अर्थविमर्शः तथा ज्ञापकञ्च विविच्यते। तथैव बहुत्र उपयोगभूतायाः सन्निपातपरिभाषायाः स्वरूपं किम्, एवं तस्याः अर्थः विग्रहादिकञ्च अस्मिन् पाठे पठामः। एवमेव विशिष्टः अर्थः तत् पङ्क्तेः कथमुपलभ्यते इति, ततश्च तस्मिन् अर्थे आश्रयमाणे भाष्यविरोधः कथं, तत्परिहारश्च कथम्, एवं परिभाषायाः लिङ्गं च किम् इत्यादि विषयान् अत्र पाठे मुख्यांशतया पठामः। पूर्वस्मिन् पाठे वयं चतस्रः परिभाषाः पठितवन्तः। स्वरविधौ व्यञ्जनमविद्यमानवत्, हल्स्वरप्राप्तौ व्यञ्जनमविद्यमानवत्, निरनुबन्धकग्रहणे सानुबन्धकस्य ग्रहणम् इति परिभाषा, एवं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इति चतस्रः परिभाषाः तस्मिन् पाठे विचारिताः। तत्र तदनुबन्धकग्रहणे अतदनुबन्धकस्य ग्रहणं नास्ति इत्यर्थबोधिकायाः परिभाषायाः विषये निषेधः प्रसक्तः। तत्र स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यतिवर्तन्ते इति तन्निषेधप्रसङ्गात् प्रकृतपरिभाषया संगतिः कल्प्यते। एवं तत्र तद्धितप्रसङ्गात् समासान्तविधिः अनित्यः इति परिभाषा प्रस्तुता वर्तते। अर्थात् लिङ्गवचनान्यतिवर्तन्ते इत्यत्र तद्धितप्रसङ्गः समागतः, तत्प्रसङ्गात् समासान्तविधिरनित्यः इति परिभाषाञ्च पठामः। ततः अनित्यभूतायाः सन्निपातपरिभाषायाः अर्धं पाठं पठामः। अर्धं भागः प्रकृतपाठे अस्माभिः विविच्यते। कुटीरः अप्कल्पम् इत्यत्र प्रक्रियां पश्यामः। कुटी इत्यत्र ह्रस्वाकुटी कुटीरः इति प्रक्रिया उच्यते। कुटी इति शब्दः नित्यं स्त्रीलिङ्गे वर्तते। तर्हि कुटीशमी शुण्डाभ्यो रः इति सूत्रेण यदा अस्माभिः रप्रत्ययः क्रियते तत् प्रकृतिभूत कुटीशब्दस्य स्त्रीत्वविशिष्टत्वात् ततः कुटीर इति शब्दस्यापि नित्यं स्त्रीत्वं प्राप्नोति। एवञ्च पुंसि प्रयोगः अनुपपन्नः खलु इति। एवमेव अप्कल्पम् इत्यत्र अप्शब्दः नित्यं बहुवचनान्तः वर्तते, एवं स्त्रियां वर्तते। तर्हि ईषदसमाप्तौ कल्पब्देश्य देशीयरः इति सूत्रेण कल्पप्रत्यये कृते अस्य कल्पप्रत्ययस्य स्वार्थिकत्वेन ततश्च अप्कल्प इति शब्दस्यापि स्त्रीलिङ्गे प्रयोगः प्राप्नोति। एवञ्च एतादृशस्थितौ इयं परिभाषा आरभ्यते। क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यतिवर्तन्ते इति।
परिभाषायाः स्वरूपं वर्तते क्वचित् स्वार्थिकाः लिङ्गवचनान् यतिवर्तन्ते इति। क्वचित् इत्यत्र बहुषु स्थलेषु इत्यर्थः। एवं स्वार्थे भवाः स्वार्थिकाः अर्थात् स्वप्रकृत्यर्थमेव अर्थं ये स्वीकुर्वन्ति ते स्वार्थिकाः अर्थात् प्रकृत्यर्थापेक्षया येषां प्रत्ययानाम् अन्यः अर्थः नास्ति ते स्वार्थिकाः। लिङ्गवचनानि अतिवर्तन्ते प्रकृतितः इत्यत्र तसि प्रत्ययः षष्ठ्यन्तात् विधीयते। यतः अयं तसिः सार्वविभक्तिकस्तसिः। एवञ्च स्वार्थिकप्रत्ययाः प्रकृतिसम्बन्धी लिङ्गानि एवं प्रकृतिसम्बन्धीनि वचनानि च अतिक्रम्य वर्तन्ते इति। तथा च कुटी इति नित्यं स्त्रियां विद्यमानात् प्रातिपदिकात् रप्रत्यये कृतेपि प्रकृतितः लिङ्गस्य अतिवर्तनात् अत्र पुंस्त्वे न काप्यनुपपत्तिः। एवमेव अपकल्पमित्यत्रापि अपशब्दस्य नित्यं स्त्रीत्वेपि नित्यं स्त्रियां प्रयोगेपि कल्पबन्तस्य नपुंसके प्रयोगे न काप्यनुपपत्तिः। प्रकृतिसम्बन्धी स्त्रीत्वस्य अतिवर्तनात् इति। सम्प्रति अस्याः परिभाषायाः ज्ञापकं किम् इति विवेचयामः। नचः स्त्रियाम् इत्यत्र स्त्रियामेव नच् प्रत्ययः विधीयते। ज्ञापकं वर्तते नच स्त्रियाम् इत्यत्र स्त्रियामिति ग्रहणं। स्त्रीलिङ्गे भावे कर्मव्यतिहारे नच् स्त्रियाम् इत्यनेन नच् विधीयते। तर्हि स्त्रीलिङ्गे भावे नच् प्रत्ययः भवति। एवञ्च तस्य भावस्य स्त्रीत्ववैशिष्ट्यमपि अस्ति। यदा स्त्रियामेव भावः भवति तदानीमेव अयं नच् प्रत्ययः भवति। एवञ्च एतादृशनजन्तात् प्रातिपदिकात् नचः स्त्रियाम् इत्यनेन ऐ प्रत्ययः विधीयते। तर्हि प्रकृतिभूत प्रातिपदिकस्य स्त्रीलिङ्गे विद्यमानत्वेन तत्र स्त्रियामिति ग्रहणस्य अपेक्षा नास्ति। यतः स्त्रियाम् इति विशेषणस्य अवसरः तदा भवति यदा प्रकृतितः तादृशः अर्थः नोपलभ्येत। सम्प्रति तु कर्मव्यतिहारे नच् स्त्रियामित्यनेन नचः स्त्रीलिङ्गे एव विधानात् नजन्ताद् विधीयमान ऐ प्रत्ययनिमित्ततया स्त्रियामित्यस्य उपयोगः नास्ति। एवञ्च तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति। क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनान् यतिवर्तन्ते इति। व्यावक्रोशी व्यावहासी इति उदाहरणम्। अत्र नजन्तात् ऐ प्रत्यये कृते अयन्तस्य स्त्रीत्वे सति तिड्ढाणे इत्यनेन ङीप् सिद्धिः प्रयोजनम् उभयत्रापि व्यावक्रोशी एवं व्यावहासी इत्यत्र। अत्र स्वांशे चारितार्थ्यं कथं भवति इति चेत् नजन्तात् ऐ प्रत्यये कृते नजन्तस्य स्त्रीत्वेपि प्रकृतेः लिङ्गवचनानाम् अतिक्रमस्य दृष्टत्वात् अत्र कदाचित् स्त्रीव्यतिरिक्ते लिङ्गे पुन्नपुंसकयोः प्रयोगे प्राप्ते स्त्रियामिति ग्रहणं स्वांशे चरितार्थं भवति। अत्र विभाषासुपो बहुच् पुरस्तात्तु इति भाष्ये तुग्रहणेन अपि एवं ज्ञाप्यते। गुडकल्पा द्राक्षा पयस्कल्पा यवागोः इति सिद्धिः तत्र प्रयोजनम्। तत्र वचनस्य व्यतिरेकः दृष्टः, अतिक्रमः दृष्टः। यतोहि तत्र ईषदूनं गुडम् इत्यस्मिन् अर्थे गुडकल्पा इति स्त्रियां प्रयोगः। एवमेव ईषदूनं पयः
पयस्कल्पा यवागोः इत्यत्र लिङ्गस्य व्यत्ययः दृष्टः। तत्र तुग्रहणं व्यर्थं व्यर्थीभूय प्रकृतिगतलिङ्गवचनानाम् अतिक्रमः बोध्यते। ततश्च समासान्तविधिः अनित्यः इति परिभाषां पठामः। सुपथी नगरी इत्यत्र समासान्तः प्राप्नोति। कथम् इति चेत् शोभनः पन्थाः यस्यां सा इति विग्रहे सु सु पथिन् सु इत्यस्मिन् विग्रहे अनेकमन्यपदार्थे इत्यनेन समासे कृते भस्य टेर् लोपः इत्यनेन पथ्यादेः भस्य टेर् लोपः स्यात् इत्यनेन इन् इत्यस्य लोपे प्रातिपदिकसंज्ञायां सुब्लुकि सुपथ इति जाते तस्मात् ङी प्रत्यये कृते सुपथी इति रूपम्। अत्र सुपथिन् इत्यत्र सुपथिन् इत्यवस्थायां नान्तलक्षणङेपि इदं रूपं सिद्ध्यते। किन्तु सुपथिन् इत्यवस्थायां ऋक्पूरब्धुः पथामानक्षे इति सूत्रेण अप्रत्ययः प्राप्नोति खलु, तेन सूत्रेण समासान्तः विधीयते। तर्हि प्रकृते समासान्तः अप्रत्ययो वा अ इति प्रत्ययो वा अथवा इनः स्त्रियामित्यनेन कप् विधीयते सः वा इति चेत् नपूजनात् इत्यनेन समासान्तानां निषेधः उक्तः। अयं च निषेधः बहुव्रीहौ सख्यक्ष्णोः स्वाङ्गात् षच् इति सूत्रपर्यन्तम् अनुवर्तते। एवञ्च तद् अतिरिच्य यः भागः वर्तते समासान्तस्थले तत्र अयं निषेधः न भवति। तथा च इनः स्त्रियाम् इति कपः ततः परत्र विद्यमानत्वेन सः कप्रत्ययः प्राप्नोति। एवञ्च तत्र नपूजनादिति निषेधः न प्रवर्तते इति कृत्वा कपि प्राप्ते सुपथी इति रूपं तु न भवति। योरनाकौ इति सूत्रे भाष्यकृता च अयं प्रयोगः कृतः सुपथी इति। एवञ्च अत्र अवश्यं कप्रत्यये प्राप्ते तदभावबोधिकां परिभाषां वयं पठामः। परिभाषायाः स्वरूपं वर्तते समासान्तविधिः अनित्यः इति। प्रकृते पूर्वत्र उदाहरणे कप्रत्ययः समासान्तः, एवञ्च सुपथी इत्यत्र सः न भवति, यतः सः अनित्यः इति। अयम् अर्थः कथं ज्ञाप्यते इति चेत् प्रतेरंश्वादयस्तत्पुरुषे इत्यत्र अंश्वादिगणे राजन् शब्दः पठितः। प्रतेरंश्वादयस्तत्पुरुषे इत्यनेन प्रतेः परे अंश्वादयः उदात्ताः भवन्ति इति तेन सूत्रेण उदात्तता विधीयते अंश्वादीनां। तर्हि प्रतेः परे अंश्वादीनाम् उदात्तता प्रयोजनं चेत् राजन् शब्दे प्रतिराजा इत्यत्र प्रतिकूलः राजा इत्यत्र प्रति इत्यस्मात् यः परः राजन् शब्दः सः उत्तरपदभूतः वर्तते। एवञ्च अंश्वादिगणपठितश्च सः प्रकृते। तथा च तस्य उदात्तत्वे सिद्धे प्रतिराजा इत्यत्र उदात्ता सिद्धिः प्रयोजनम्। एवमेव प्रतिकूलः राजा इति तस्य विग्रहः। इदानीं तेषाम् अंश्वादिगणपाठे उदात्ताः इत्यनेन अन्त्योदात्तत्वं प्रयोजनम्। वस्तुतः इदं प्रयोजनं राजाः सखेभ्यश्टच् इति सूत्रेण टच् प्रत्ययः यदा भवति तदानीमपि सिद्ध्यते। यतोहि
राजाः सखेभ्यश्टच् इति सूत्रेण यदा टच् प्रत्ययः क्रियते तदानीम् अयं चित् भवति। चितः इति सूत्रेण चितः सप्रकृतिकस्य अन्तः उदात्तः इत्यनेन उदात्तत्वं विधीयते। तर्हि अंश्वादिगणपठित राजन् शब्दस्य उदात्तत्वसिद्धिः प्रयोजनं चेत् तादृशप्रयोजनं राजाः सखेभ्यश्टच् इति सूत्रेण टचापि साधयितुं शक्यते खलु। एवञ्च इदम् अंश्वादिगणपठनं तत्र व्यर्थं भवति। व्यर्थीभूय समासान्तविधिः अनित्यः इति परिभाषां ज्ञापयति। ज्ञापितायां तु तस्यां परिभाषायां तत्र समासान्तप्रत्ययस्य टचः अनित्यत्वात् अन्तोदात्तत्वाय तत्र गणे पाठेन स्वांशे चारितार्थ्यं सिद्ध्यते। ततश्च सन्निपातपरिभाषां प्रकृते पठामः। सन्निपातपरिभाषा अत्र शास्त्रे बहु प्रयोजनवती वर्तते। एवं दोषाः अपि सन्ति, किन्तु परिभाषा तु अवश्यम् आश्रयणीया इति भाष्यकृन्मतम्। अत्र एवम् अवतार्यते इयं परिभाषा शत इत्यस्मात् प्रातिपदिकात् जस् प्रत्यये कृते जशसोषिः इत्यनेन शिभावः, शित्वाच्च सर्वादेशः। एवं शत इ इति जाते नपुंसकस्य झलचः इति सूत्रेण नुमागमः भवति। नुमः मित्वात् मिदचोन्त्यात् परः इत्यनेन अन्त्यादचः परः भवति। एवञ्च शत इत्यस्मात् नुमागमे कृते शतन् इति सम्प्रति नान्तसंख्यावाचकता अस्य प्राप्ता। तर्हि नान्तसंख्यावाचकत्वे सति अत्र षड्भ्यो लुक् इति सूत्रेण लुक् स्यात्। षट्संज्ञकेभ्यः परयोः जशसोः लुक् तेन सूत्रेण विधीयते। यद्यपि शतशब्दस्य नित्यैकवचनान्तता कोशादिषु उक्ता, तथापि तादृशानां शतानां बहत्वविवक्षायाम् एतादृशं रूपं सम्भवति। तथा च इदानीं षड्भ्यो लुक् इत्यनेन लुक् प्राप्नोति, लुकि सति शतानि इति रूपं न भवति। एवमेव सहस्राणि इति रूपमपि न स्यात्। तथैव दीङ् धातोः दीङ् क्षये इति धातुः, तस्मात् कर्तरि लुङ्लकारे च्लि विकरणे च्लेस्सिज् इत्यनेन सिजादेशे दि स ता इति जाते उप आङ् पूर्वक योगे उप आङ्भ्यां योगे उप दि स ता इति जाते तत्र मीनाति मिनोति दीङां ल्यपि च इति सूत्रेण अशित् एज् निमित्ते आत्वं विधीयते। तथा च दा स ता इति जाते उपादास्ता आडागमे सवर्णदि आटश्च इति सूत्रेण वृद्धौ च उपादास्ता इति सिद्धान्ते रूपम्। किन्तु प्रकृते मीनाति मिनोति दीङां ल्यपि च इति सूत्रेण यदा आत्वं क्रियते तदानीं तस्य दाधाघदाप् इति सूत्रेण दारूपत्वं प्राप्तम् इति कृत्वा तस्य घुसंज्ञा स्यात्। यदि घुसंज्ञा स्यात् तर्हि स्थाघ्वोरिच्च इत्यनेन अनयोः इदादेशः स्यात् सिच्च कित् स्यात् इत्यनेन सिचः कित्वमपि स्यात्, स्थाघ्वोः इत्वमपि स्यात्। इदं हि आत्वम् अकित्वन्निमित्तीकृत्य आगतं। सम्प्रति आत्वे कृते घुसंज्ञाप्राप्तिद्वारा कित्व भञ्जनं प्रतिनिमित्तता स्यात्। यदि कित्वं भवति तर्हि इत्वमपि स्यात्। एवं प्राप्ते तथा च उपादास्ता इति रूपं तु न भवति। इति स्थितौ प्राप्तायां
परिभाषा आरब्धा सन्निपातलक्षणो विधिः अनिमित्तं तद्विघातस्य इति। सन्निपातः नाम द्वयोः सम्बन्धः। अत्र लक्षणशब्दः निमित्तपर्यायवाची तथा च सन्निपातः द्वयोः सम्बन्धः लक्षणं निमित्तं यस्य सः सन्निपातलक्षणः। अन्यपदार्थः विधिः। विपूर्वक धाधातोः किप्रत्यये विधिः इति रूपम्। अयं च किप्रत्ययः यद्यपि भावे विहितः सम्प्रति तु कर्मणि आश्रियते। एवञ्च तद्विघातस्य इत्यत्र तं विहन्ति इत्यस्मिन् अर्थे तम् इति कर्मवाचकं वर्तते। एवञ्च कर्मण्युपपदे धातोः अण् इत्यर्थकेन कर्मण्यण् इति सूत्रेण अण् प्रत्ययः उपधावृद्धिः एवं हनस्तोचिण्णलोः इत्यनेन तत्वे च तद्विघातः तं विहन्ति इति तद्विघातः इत्यनेन तद्रूपं सिद्ध्यते। तथा च सन्निपातलक्षणो विधिः द्वयोः सम्बन्धं निमित्तीकृत्य जायमानः विधिः तादृशसम्बन्धविघातक विध्यन्तरं प्रति निमित्तं न भवति इति अर्थः लभ्यते। एवञ्च शतानि इत्यत्र शत इ इत्यवस्थायां नुमागमः प्रवृत्तः नपुंसकस्य झलचः इत्यनेन। अयं नुमागमः आगत्य षट्संज्ञाञ्च प्राप्य ततः जस् प्रत्यय आदेशभूत शि इत्यस्य लुकं प्रति निमित्तं न भवति। एवमेव उपादास्ता इत्यत्र अशित् एज् निमित्ते एव आत्वं विधीयते। एज् निमित्तता च कदा भवति? यदा किति च किङिति च इति सूत्रेण निषेधः न भवति तदा। तर्हि प्रत्यये यदा कित्वं न भवति तदानीमेव सः प्रत्ययः एज् निमित्तः भवति। एवञ्च अशित् एज् निमित्ते इत्युक्ते अकित्वरूपं निमित्तम् आदाय अत्र आत्वं प्रवृत्तम्। इदम् आत्वं घुसंज्ञासम्पादनद्वारा तादृश अकित्व भञ्जक कित्वविधिं प्रति कित्वे सति अनयोः धात्वोः दा धा रूपयोः इत्वविधिं प्रति च निमित्तं न भवति। अतः शतानि सहस्राणि इत्यत्र अनया परिभाषया लुक् एवं अकित्व भञ्जनरूप दोषः वारितः। इयञ्च परिभाषा उपजीव्यविरोधस्य अयुक्तत्वमूलक न्यायमूला वर्तते। उपजीव्यविरोधः अयुक्तः इति उच्यते। उपजीव्यः नाम उपजीवयति इति उपजीव्यः। उप इति उपसर्गपूर्वक जीवधातोः णिच् प्रत्यये कृते अचो यत् इत्यनेन यत् प्रत्यये उपजीव्यः इति रूपं सिद्ध्यते। लोके राजा उपजीवयति, पुरुषः तत्समीपे उपजीवति, उपजीवकः। एवञ्च यम् आश्रित्य अयं जीवति उपजीवकः पुरुषः तस्य उपजीव्येन राज्ञा सह विरोधः अयुक्तः इति हेतोः अत्र उपजीव्यविरोधस्य अयुक्तत्वमूलक इयं परिभाषा अस्माभिः ज्ञायते। किञ्च अत्र परिभाषायां ययोः सम्बन्धः सः पौर्वापर्यनिमित्तकः एव भवेत् इति आग्रहः नास्ति। विशेषणविशेष्यरूप सम्बन्धोऽपि ग्रहीतुं शक्यः। वक्ष्यमाण उदाहरणानुरोधेन अयमर्थः स्पष्टीभविष्यति। ग्रामणिकुलम् इत्यत्र ग्राम इत्युपपदपूर्वक णि धातोः क्विप्रत्यये कृते ग्रामणीः इति रूपं। ग्रामण्यः कुलं ग्रामणिकुलम् इति
उत्तरपदनिमित्तकः ह्रस्वः इको ह्रस्वोऽन्यो गालवस्य इत्यनेन इगन्त्यस्य पूर्वपदस्य उत्तरपदे परतः ह्रस्वः विहितः। एवञ्च ग्रामण्यः कुलं ग्रामणिकुलम् इति एकं रूपम्। अनन्तरं कुले एव ग्रामनयनकर्तृत्वम् आरोप्यते, अतः इदं कुलं ग्रामनयनकर्तृ। वस्तुतः कुलस्थस्यैव तत्कर्तृत्वं सम्भवति, तथापि तच्च कर्तृत्वं तस्मिन् कुले आरोप्य प्रयोगः क्रियते। एतावता समस्तम् इति एकम् एवम् असमस्तम् इति एकम् इति प्रयोगद्वयं लभ्यते। ग्रामण्यः कुलं ग्रामणिकुलम् एवं ग्रामणिकुलम् इति। अत्र अजन्तत्वप्रातिपदिकत्वसन्निपातेन ह्रस्वो नपुंसके प्रातिपदिकस्य इति ह्रस्वः भवति व्यस्तप्रयोगे। एवञ्च प्रातिपदिके विद्यमान अजन्तत्वप्रातिपदिकत्वरूपाः धर्माः न पौर्वापर्यनिमित्तकाः। यतः एकस्मिन्नेव प्रातिपदिके अजन्तत्वं वर्तते एवं प्रातिपदिकत्वं वर्तते। तथा च अजन्तत्वप्रातिपदिकत्वरूप विशेषणविशेष्यभावरूपसन्निपातेन जातः ह्रस्वः अयं तादृशसम्बन्धविघातक तुग्विधिं प्रति निमित्तं न भवेत्। अत्र णीधातोः क्विपि कृते कृतस्य तस्य प्रत्ययलक्षणेन पित्परकत्वम् आदाय अत्र तुक् आपाद्यते। एतदापादनपरभाष्येण सर्वविधसन्निपातः अर्थात् विशेषणविशेष्यभावरूपसन्निपातः अपि अत्र परिभाषायाम् आश्रयणीयः इति ज्ञायते। एवं समस्तप्रयोगे ग्रामण्यः कुलं ग्रामणिकुलम् इति तदानीमपि इगन्तत्व पूर्वपदत्वरूपसन्निपातेन जातः ह्रस्वः तुगागमे सति प्रातिपदिकस्य इगन्तता हननं प्रति निमित्तं जातम्। एवञ्च अत्रापि इगन्तत्व पूर्वपदत्वरूपसन्निपातभङ्गः जातः इति हेतोः एतादृश उदाहरणपर भाष्यप्रामाण्येन सर्वविधसन्निपातः अर्थात् विशेषणविशेष्यभावरूपसन्निपातः अपि प्रकृतपरिभाषायां ग्राह्यः इति ज्ञायते। अत्र एवम् अन्तरङ्गपरिभाषया तुगागमस्य वारणं सम्भवति इति शङ्का क्रियते। यतः तुगागमः अन्तरङ्गः वर्तते। ह्रस्वः समस्तप्रयोगे उत्तरपदनिमित्तकः इति हेतोः ह्रस्व तुगागमनिमित्तभूत क्विबपेक्षया बहिर्भूत उत्तरपदनिमित्तीकृत्य ह्रस्वः प्राप्नोति इति। व्यस्तप्रयोगे च नपुंसकत्वरूप अर्थकृत बहिरङ्गत्वम् आदाय च तस्य बहिरङ्गत्वम् एवं तुगागमस्य च अन्तरङ्गत्वं वर्तते। तथा च अन्तरङ्गे तुगागमे बहिरङ्गः ह्रस्वः असिद्धः। असिद्धः इति हेतोः प्रकृतपरिभाषया वारणं नापेक्षितम् इति। किन्तु अर्थकृतबहिरङ्गत्वम् अत्र शास्त्रे नाश्रीयते। यतोहि तत् पूर्वं प्रतिपादितम्। एवम् अधी ई क्त्वा इत्यवस्थायाम् अधीत्या इति रूपे अधी ई क्त्वा इत्यवस्थायां तुग्विषये अन्तरङ्गपरिभाषा न प्रवर्तते इत्यपि ज्ञायते। यतोहि अधी ई क्त्वा इत्यवस्थायाम् अधी ई इत्यनयोः सवर्णदीर्घः प्राप्नोति एवम् ई क्त्वा इत्यत्र ल्यबादेशः प्राप्नोति। पदद्वयसम्बन्धिवर्णद्वयापेक्षः सवर्णदीर्घः बहिरङ्गः, तुक्तु अन्तरङ्गः वर्तते। क्त्वा प्रत्ययस्य ल्यबादेशे कृते तुगागमः प्राप्नोति। एवञ्च तुक्तु अन्तरङ्गः वर्तते। तर्हि तुग्रहणं व्यर्थं। कुतः? पदद्वयसम्बन्धिवर्णद्वयापेक्षसवर्णदीर्घदृष्ट्या तुगागमस्य अन्तरङ्गत्वात् अन्तरङ्गे तुगागमे कर्तव्ये तस्य असिद्धत्वात् ह्रस्वस्य सत्वेन
तुगागमे सिद्धे षत्वतुको रसिद्धः इत्यत्र असिद्धत्वं न बोधनीयं। तत्र तुगागमे कर्तव्ये असिद्धत्वं बोधितमिति हेतोः तत् तुग्ग्रहणम् एवं बोधयति तुग्विषये अन्तरङ्गपरिभाषा न प्रवर्तते इति। एवञ्च व्यस्ते समस्ते च अनया परिभाषया वारणं न युक्तम् इति प्रकृतार्थः। एवञ्च सन्निपातपरिभाषया एव वारणं कर्तव्यम् इति। अत्र च भाष्ये दक्ष इ इत्यत्र पौर्वापर्यसन्निपातः नास्ति। यतः दाक्षिः इति उदाहरणं दत्तं दोषेषु। तत्र अदन्तत्वप्रातिपदिकत्वसन्निपातेन जातः प्रत्ययः अत इति ई प्रत्ययः तादृश प्रातिपदिकस्य अदन्तत्वविघातक यस्येति च इति लोपं प्रति निमित्तं न भवेत् इति। एवञ्च अत्र पौर्वापर्यरूपसन्निपातः नाश्रितः, किन्तु विशेषणविशेष्यभावरूपसन्निपातः एव आश्रितः इति स्पष्टम् अवगम्यते। अत्र एवं भाष्यविरोधः भवितुमर्हति इति शङ्का। यतः सन्निपातशब्देन पूर्वपरयोरेव सम्बन्धः गृह्यते चेत् दाक्षिः इत्यत्र इयं परिभाषा न प्रवर्तेत। तत्र एकदेशिना एवं समाहितं तर्हि अंगसंज्ञा तर्हि अनिमित्तं स्यादिति इति। अर्थात् दक्ष इ इत्यवस्थायाम् अदन्तप्रकृति ई सन्निपातेन अंगसंज्ञा प्रवृत्ता। अतः अंगसंज्ञा सन्निपातलक्षणविधिः यतोहि पौर्वापर्यरूप प्रत्ययस्य प्रकृतेश्च आश्रयणात् तत्र सन्निपातपरिभाषा प्रवर्तते इति। एवञ्च यस्येति लोपे कृते अदन्तत्वविघातात् यस्येति लोपः न संभवेत् खलु इति। अतः वर्णाश्रयः प्रत्ययः वर्णविचालस्यानिमित्तं दाक्षिः इति परिभाषायाः दोषकथनावसरे यद्यपि अंगसंज्ञायाः निमित्तता उक्ता, किन्तु इदं समाधानम् एकदेशिनः वर्तते। तत् कथम् इति चेत् उच्यते वर्णाश्रयः प्रत्ययो वर्णविचालस्यानिमित्तं दाक्षिः इति भाष्यं। तत्र वार्तिकस्य आशयः एवं वर्तते, वर्णनिमित्तकः प्रत्ययः वर्णलोपस्य निमित्तं न भवति। यदि पूर्वपरसम्बन्धः एव सन्निपातशब्देन गृह्यते तदानीं शैवः गार्ग्यः वैनतेयः इत्यादावपि शिवस्य अपत्यम् इत्याद्यर्थे शिवादिभ्योऽण् इत्यनेन अणि शैवः इति यस्येति च इति लोपे कृते रूपं भवति, किन्तु यस्येति च इति लोपः एव न स्यात्। अपि च तत्र यस्येति च इति लोपस्य अभावे तादृशानां रूपाणां कथनमेव विरुद्धं स्यात्। अतः तत् एकदेशिभाष्यम् इति निश्चीयते। यदि विशेष्यविशेषणभावरूपसन्निपातस्य अत्र ग्रहणं तर्हि ग्रामणिकुलं ग्रामणिपुत्रः इत्यत्र अनया परिभाषया तुग्वारणसम्भवे अन्तरङ्गपरिभाषया कुतः तुग्वारणं करोति भाष्यकारः इत्यपि प्रश्नः भवितुमर्हति। एवञ्च ज्ञायते परिभाषायां सन्निपातशब्देन विशेष्यविशेषणभावरूपसम्बन्धस्य ग्रहणं नास्ति इति चेत् अयमपि दोषः वारितप्रायः एव भवति। तत् कथमिति चेत् ग्रामणिकुलं ग्रामणिपुत्रः इत्यत्र उत्तरपदनिमित्तके ह्रस्वत्वे कथञ्चित् बहिरङ्गपरिभाषयापि वारणं सम्भवति इत्यभिप्रायेण एकदेशिना कृन्मेजन्तः इति सूत्रे ह्रस्वस्य पितिकृतितुक् इति सूत्रे च वारणं कृतं। किन्तु ग्रामणिकुलं ग्रामणिपुत्रः इति परिभाषाफलत्वेन कृन्मेजन्तः इति सूत्रे वार्तिककारेण उपन्यस्तम्। अपि च कथञ्चित् उत्तरपदनिमित्तकह्रस्वत्वे वारणसम्भवेपि व्यस्तप्रयोगे वारणं तु
न भवति। अपि च तुग्विषये अन्तरङ्गपरिभाषा न प्रवर्तते इति षत्वतुकोरसिद्धः इत्यत्र तुग्ग्रहणेन ज्ञापितम् इति न विस्मर्तव्यम्। तथा च अयं भाष्यविरोधः अकिञ्चित्करः। सन्निपातलक्षणविधित्वम् अस्याः लिङ्गं भवति, यतः लिङ्गवती परिभाषा इति उच्यते। अर्थात् द्वयोः सम्बन्धनिमित्तीकृत्य जायमानः विधिः तादृशसम्बन्धविघातकविधिं प्रति निमित्तं न स्यात् इत्युक्तम्। शतानि एवम् उपादास्ता इत्यत्र नपुंसकस्य झलचः इत्यनेन यः नुमागमः विहितः सः सन्निपातलक्षणः। अजन्तप्रातिपदिकप्रत्ययसन्निपातेन सः नुमागमः जातः। एवम् उपादास्ता इत्यत्र अशित् एज् निमित्ते एव आत्वं विधीयते इति हेतोः तदप्यात्वं दीङ् धातु अशित् एज् निमित्तरूप सन्निपातमाश्रित्य प्रवृत्तमिति हेतोः सन्निपातलक्षणविधेः लिङ्गम् अर्थात् सन्निपातलक्षणविधित्वमेव अत्र वर्तते इति कृत्वा तत्परिभाषा संचारेण तत्र दोषः वार्यते। एवञ्च शतानि इत्यत्र न लुक्, उपादास्ता इत्यत्र न अकित्वं, न अकित्वस्य भङ्गः, एवञ्च कित्वं न भवति।